सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते। महालक्ष्मी महासरस्वती महाकाली त्रिगुणात्मिका शक्तिस्वरूपिणी श्रीमाता व्याघ्रेश्वरीभ्यो नमः। ॐ भद्रं कर्णे विशृणुयाम देवां भद्रं पशवरेत्राः स्थिरैरैषष्ठवागुं स्वस्ति नोभिः वेशमदेवयताहीनो इन्द्रो रुद्रश्रवाः स्वस्ति नो पूषा विश्ववेदाः स्वस्ति नो नक्तारो अरिष्टनेमिः। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्महीं लक्ष्मीं जातवेदोम आवहं ताम आवह जातवेदों लक्ष्मीर्मनपगामिनीं यस्यां हिरण्यं विन्देहं गामश्वं पुरुषानहम् अश्वपूर्वावृतमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीः मुपहवे श्रीमां देवीषु शतां कांसोऽस्मितां हिरण्यप्राकारमार्द्वाचलन्ति तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णामि त्वामिहोपत्वये श्रियं मनसकावमाकोदिं वाचस्य पत्तवशुनां रूपमन्नश्रमहीं शयतामिषः कर्दमेन प्रजाभूतमभिसम्भवकर्दं श्रियं वासयम्युकुलें मातरं पद्ममालिनीम् अपस्रन्त जिघ्नानि चिक्लितसमयगृहिणी च देवीं मातरं श्रियं वासयम्युकुलें आर्द्रां पुष्करणीं पुष्टिपिङ्गळां पद्ममालिनीं चन्द्रां हिरण्महीं